सती नमः, साध्वी नमः, भवप्रीता नमः, भवानी नमः, भवमोचनी नमः, आर्या नमः, दुर्गा नमः, जया नमः, आद्या नमः, त्रिनेत्रा नमः, शूलधारिणी नमः, पिनाकधारिणी नमः, चित्रा नमः, चन्द्रघण्टा नमः, महातपा नमः, मनः नमः, बुद्धि नमः, अहङ्कारा नमः, चित्तरूपा नमः, चित्ता नमः, चिती नमः, सर्वमन्त्रमयी नमः, सत्ता नमः, सत्यानन्दस्वरूपिणी नमः, अनन्ता नमः, भाविनी नमः, भाव्या नमः, भव्या नमः, अभव्या नमः, सदागती नमः, शाम्भवी नमः, देवमाता नमः, स्वरूपिणी चिन्ता नमः, रत्नप्रिया नमः, सर्वविद्या नमः, दक्षकन्या नमः, दक्षयज्ञविनाशिनी नमः, अपर्णा नमः, अनेकवर्णा नमः, पाटला नमः, पाटलावती नमः, पट्टाम्बरपरिधाना नमः, कलमञ्जीररञ्जनी नमः, अमेयविक्रमा नमः, क्रूरा नमः, सुन्दरी नमः, सुरसुन्दरी नमः, वनदुर्गा नमः, मातङ्गी नमः, मतङ्गमुनिपूजिता नमः, ब्राह्मी नमः, माहेश्वरी नमः, ऐन्द्री नमः, कौमारी नमः, वैष्णवी नमः, चामुण्डा नमः, वाराही नमः, लक्ष्मी नमः, पुरुषाकृति नमः, विमला नमः, उत्कर्षिणी नमः, ज्ञाना नमः, क्रिया नमः, नित्या नमः, बुद्धिदा नमः, बहुला नमः, बहुलप्रेमी नमः, सर्ववाहनवाहना नमः, निशुम्भशुम्भहननी नमः, महिषासुरमर्दिनी नमः, मधुकैटभहन्त्री नमः, चण्डमुण्डविनाशिनी नमः, सर्व असुरविनाशा नमः, सर्वदानघातिनी नमः, सत्या नमः, सर्वशास्त्रधारिणी नमः, अनेकशस्त्रहस्ता नमः, अनेक अस्त्रधारिणी नमः, कुमारी नमः, एककन्या नमः, कैशोरी नमः, युवती नमः, यतिः नमः, अप्रौढा नमः, प्रौढा नमः, वृद्धमाता नमः, बलप्रदा नमः, महोदरी नमः, मुक्तकेशी नमः, घोररूपा नमः, महाबला नमः, अग्निज्वाला नमः, रौद्रमुखी नमः, कालरात्रि नमः, तपस्विनी नमः, नारायणी नमः, भद्रकाली नमः, विष्णुमाया नमः, जलोदरी नमः, शिवदूती नमः, कराली नमः, अनन्ता नमः, परमेश्वरी नमः, कात्यायनी नमः, सावित्री नमः, प्रत्यक्षा नमः, ब्रह्मवादिनी नमः, सर्वशास्त्रमयी नमः।